नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च सुधर्मां श्रोतुं साम्प्रतं सुधर्मा श्रूयताम्। भारतीय जनता पक्षः दिग्विजेता। नवदेहली। चतुर्विंशत्योत्तर द्विसहस्रतमे वर्षे प्रचलिष्यमाणस्य लोकसभायाः निर्वाचनस्य पूर्वान्त्यस्पर्धा इत्येव परिगणितस्य पञ्चराज्यानां विधानसभा निर्वाचनेषु भारतीय जनता पक्षो जयं प्राप्नोत्। राजस्थान राज्ये, छत्तीसगढ़े, मध्य प्रदेशे च भारतीय जनता पक्षस्य स्पर्धिनः अधिकानि मतानि प्राप्य राज्यत्रये विजयिनो भवन्। प्रधानमंत्री श्री नरेंद्र मोदी विजय विषये हर्षं प्राकटयत्। भारतीय जनता पक्षस्य अभिमानिनः गानं नृत्यं च कुर्वाणाः सर्वत्र ससम्भ्रमम् आचरन्। अन्यत्र पुनरुज्जीवनस्य स्वप्नं पश्यतः कांग्रेस पक्षस्य तीव्रः मुखभङ्गः जनैः मतदानेन कारितः। एतत् फलितं लोकसभायाः निर्वाचनात् पूर्वं भारतीय जनता पक्षाय त्रिगुणात्मकं शक्तिवर्धकम् औषधं प्रदत्तम् इव वर्तते। एतेन अग्रिमे लोकसभा निर्वाचने भारतीय जनता पक्षस्य विजयाय भूरिबलं प्राप्तम् इति ज्ञायते। पूर्वमधिकारे विद्यमानं मध्य प्रदेशं रक्षित्वा राजस्थान छत्तीसगढ़ राज्ये च भारतीय जनता पक्षः स्वबाहुषु स्वयकरोत्। श्रोतार अग्रे सरामः। तेलंगाना राज्ये कांग्रेस पक्षस्य विजयः। हैदराबाद। तेलंगाना राज्ये चंद्रशेखर रावस्य भारत राष्ट्र समित्याख्यः पक्षः भूतपूर्वं पराभवं प्राप्नोत्। कांग्रेस पक्ष अधिकानि स्थानानि विजित्य अधिकार सिंहासनारोहणं कर्तुम् अर्हतां प्राप्नोत्। भारतीय जनता पक्षस्य प्रयत्नाः अत्र साफल्यं न लभन्त। कांग्रेस पक्षस्य श्री रेवंत रेड्डी तेलंगाना मुख्यमंत्री भविष्यति इति ज्ञायते। चलचित्र नटस्य पवन कल्याणस्य पक्षो मुखभंगं प्राप्नोत्। तस्य न कोऽपि अभ्यर्थी विजयवान्। नूतना पक्षाः विजयस्य आशया उत्पाद्यन्ते च शीघ्रमेव भ्रम निरसनेन विलीयन्ते। अद्य मिजोरम राज्यस्य मतगणना सञ्जाता। तत्र प्रादेशिक पक्षयोः एव प्राबल्यम्। मिजोराम विधानसभा निर्वाचन त्रयोविंशत्योत्तर द्विसहस्र मिजोराम नेशनल फ्रंट 10 स्थानानि प्राप्नोत्। जोरम पीपल्स मूवमेंट पक्षः बहुमतैः 27 स्थानानि प्राप्य विजयम् अलभत। भारतीय जनता पक्षः स्थानद्वयं प्राप्नोत्। कांग्रेस एकं स्थानं प्राप्नोत्। श्रोतार अग्रे सरामः। मिचोंग चंडमारुताघातः भुवनेश्वरं बंगालखाते मिचोंग चंडमारुतः सञ्जातः अद्य प्रातः आन्ध्रप्रदेशस्य समुद्रतीरं प्रति 10 किलोमीटर 90 किलोमीटर वेगेन अघट्टयत्। परिणामरूपेण कर्णाटकेपि साधारणरूपेण वर्षा आसीत्। आन्ध्रप्रदेशस्य नेल्लूरु मच्छलिपत्तनयोः करावलीतीरम् अघट्टयत्। इदानीं वायव्यदिशि प्रचलन् वर्तते। तमिलनाडुराज्ये महतीवृष्ट्या चेन्नई नगरे मदुरवोयल पोरुर सालिग्रामं सर्वाकम इत्यादि प्रदेशेषु वृष्टि जलावृताः गृहबन्धने सन्ति। व्यासर्पड्डी बेसिन सेतु मध्ये जलस्तरः अपाये स्थितः इति कारणेन 11 रैल्यानानि स्थगितानि। तमिलनाडु राज्य मुख्यमंत्री एन.के. स्टालिनः चण्डवातस्य ह्रासपर्यन्तं गृहे एव स्थातुं व्यज्ञापयत्। नियन्त्रण प्रकोष्ठतः सर्वेक्षणम् अकरोत्। श्रोतार अग्रे सरामः। भ्रष्टेभ्यः जनतया स्पष्ट संदेश। नवदेहली। त्रिषु राज्येषु भारतीय जनता पक्षस्य स्पष्ट बहुमत प्रदानेन भ्रष्टेभ्यः नागरिकाः जागराम् अयच्छन्। विपक्षाः स्वेषां परिवर्तनं न कुर्वन्ति चेत् वयं बहिः प्रेषयिष्यामः इति मतदातारः स्पष्ट
इति स्पष्टरीत्या अवोचत्। केन्द्र सर्वकारेण कृताभिवृद्धेः जनानां च मध्ये यः कोऽपि आगन्तुं न शक्नोति तथा प्रयत्ने कृते जना एव तेषां विचारणां कुर्वन्ति। राष्ट्रविरोधिभ्यः कार्येभ्यः पुरस्कारं न ददतु इति कांग्रेस विपक्षान् च सूचयामि। यदि पुरस्कारः क्रियते जनाः एव भवतः पराजिष्यन्ति इति प्रधानी नरेन्द्र मोदी निर्वाचनफलितं दृष्ट्वा भाषत। मतदातॄन् प्रत्यपि भूरिशः धन्यवादान् समर्प्य भवतां विश्वासं वयं रक्षिष्यामः, दत्ताः आश्वासनाः पूरयिष्यामः इति च कथयत्। श्रोतारः अग्रे सरामः। नौकादिनचरणे प्रधानिनः सन्देशः। मुम्बै। प्रधानी श्री नरेन्द्र मोदी भारतीय नौका विभागस्य कुटुम्बजनेभ्यः नौकादिनाचरणनिमित्तं शुभाशंसनम् अकरोत्। नौदिनाचरणं महाराष्ट्रस्य सिन्धुदुर्गप्रदेशे आयोजितम् आसीत्। प्रधानमन्त्री छत्रपति श्री शिवाजी महाराजस्य पुत्तलिकां लोकाय अर्पयत्। नौदलेन आयोजिते ऑपरेशनल डेमोन्स्ट्रेशन कार्यक्रमे उपस्थितो भवत्। इदं प्रथमतया बृहत् नौकादिन कार्यक्रमः नौनिस्थानस्य रहितप्रदेशे आयोजितोऽस्ति। श्रोतारः अग्रे सरामः। जय जोशेः सारथ्यं जयपुरं राजस्थाने भारतीय जनता पक्ष विधानसभायाः निर्वाचने जयं प्राप्नोत्। एतस्य विजयस्य नेपथ्ये केन्द्र सचिवः प्रहलाद जोशी प्रमुखं पात्रं निर्वहत्। राजस्थानस्य निर्वाचने भारतीय जनता पक्षस्य प्रहलाद जोशी निर्वाहकः आसीत् इति स्मर्तव्यम्। पूर्वं निर्वाचन संदर्भे उत्तराखण्डेपि प्रहलाद जोशी निर्वाहको भूत्वा विजयाय पर्यश्राम्यत। श्रोतारः अग्रे सरामः। नवविंशत्यधिक-द्विसहस्रतमे वर्षे विश्वक्रीडाकूटे भारतस्य इच्छा नवदेहली नवविंशत्युत्तर-द्विसहस्र नवविंशत्युत्तर-द्विसहस्रतम वर्षस्य विश्व एथलेटिक्स चैंपियनशिप इति अस्य आतिथ्यं वोढुं भारतराष्ट्रम् आसक्तिं प्रादर्शयत्। आतिथ्यदायित्वं प्राप्तुं सिद्धता क्रियमाणा वर्तते इति भारतीय एथलेटिक्स फेडरेशन असूचयत्। एतावता पूर्वं सप्तविंशति-अधिक-द्विसहस्रतम वर्षस्य विश्वक्रीडाकूटस्य आतिथ्य स्वीकरणे भारतम् आसक्तिं व्यक्त्यकरोत्। परम् इदानीं स्वयोजनायाः परिवर्तनं कृतम् इति AFI उपाध्यक्षा अंजु बाबी जॉर्ज अकथयत्। 37-अधिक-द्विसहस्रतम वर्षस्य ओलिम्पिक्स 30-अधिक-द्विसहस्रतम वर्षस्य कनीयसाम् ओलिम्पिक्स क्रीडयोः स्पर्धायाम् इति क्रीडयोः स्पर्धाभ्याम् आतिथ्य स्वीकरणे भारतस्य आसक्तिः वर्तते। ततः पूर्वं देशे भारते विश्वक्रीडाकूटे प्रवृत्ते उत्तमोऽनुभवः प्राप्यते इति अंजु बाबी जॉर्ज अवोचत्। श्रोतारः अग्रे सरामः। ऑस्ट्रेलिया विरुद्ध भारत जयः बेंगलुरु। ऑस्ट्रेलिया विरुद्ध 4-1 सरणी जयस्य आत्मविश्वासेन भारतस्य युवगणः दक्षिणाफ्रिकां गन्तुं सिद्धो वर्तते। भानुवासरे चिन्नस्वामी क्रीडाङ्गणे प्रवृत्तायां सरणेः पञ्चम्याम् अन्तिमस्पर्धायां भारताय 6 धावनात्मको विस्मयकरो विजयः प्राप्तः। सामान्यतः धावनधारायै साक्षीभूतं चिन्नस्वामी क्रीडाङ्गणं भानुवारे अल्पाङ्क स्पर्धाम् अपश्यत्। प्रथमं यष्टिताडनं कृतवतः भारतस्य श्रेयस अय्यरस्य अर्धशतकम् अक्षर पटेलस्य संघर्षस्य सहकारेण 20 प्रयासे 8स्तोभने भारतगणः 6+100 धावनानि प्राप्नोत्। बृहल्लक्ष्यम् इव अदृष्टेपि भारतीय स्पिन्नराणां पुरा ऑस्ट्रेलिया धावनानि प्राप्तुं कष्टम् अलभत। श्रोतारः अग्रे सरामः। योगी श्री अरविंद घोषः भारतस्य आधुनिक दार्शनिकेषु विशिष्टपूर्णं स्थानं भजते। श्री अरविंद वर्यः। श्री अरविंदो वर्यः भारतस्य आधुनिक दार्शनिकेषु विशिष्टपूर्णं स्थानं भजते।
अयं महाशयः द्विसप्तत्यधिक-अष्टादशशततमवर्षस्य आगस्ट् 15तमे दिनाङ्के कोलकाता नामके नगरे अजायत। एषः आदौ बंगाल प्रान्ते आङ्ग्लप्रभावितां जीवनपद्धतिं परिवर्तयितुं भारतीयसंस्कृतिं जनाः अनुसर्तुं च महान्तं प्रयत्नं कृतवान्। यद्यपि तस्य पिता नास्तिको भूत्वा आङ्ग्लजीवनपद्धत्यां तं पोषयत्, तथापि सः पाश्चात्य देशेषु विद्याभ्यासं समाप्य भारतं पुनः आगत्य संस्कृतादि भारतीय भाषाणां विस्तृतम् अध्ययनं कृतवान्। स्वक्रान्तिकारी विचारैः सह आङ्ग्लैः कारागृहे स्थापितः। तदनन्तरं बहुवर्षपर्यन्तं सः पाण्डिचेरी नगरे स्वजीवनं यापितवान्। स्वामी विवेकानन्दस्य विचारैः प्रभावितः एषः भारतीय आध्यात्मिक मार्गेण जीवन सफलतां प्राप्तुं मार्गं दर्शितवान्। क्रिस्ताब्दस्य 50-उत्तर-9शतं वर्षस्य डिसेम्बर् मासस्य 5मे दिने सः दिवम् अगात्। पाण्डिचेरी नगर्यां श्री अरबिन्दो वर्येण संस्थापितम् आश्रमपदम् एतेन अध्यापितस्य विचारान् समाजे प्रसरत् अस्ति। श्रोतारः अग्रे सरामः। मन्दिरोद्घाटनात् पूर्वं विमाननिस्थानकम् अयोध्या। श्रीराम मन्दिरस्य उद्घाटनायाः पूर्वं तन्नाम डिसेम्बर 15 दिनाङ्काभ्यन्तरे अयोध्यायाम् अन्ताराष्ट्रिय विमानस्थानकस्य प्रथमस्तरस्य कार्यं समापयिष्यते इति उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथो वदत्। शनिवासरे विमानयान विभागस्य राज्य सचिवेन सिंधिया वर्येण नागरिक विमानयान विभागस्य राज्य सचिवेन वी.के. सिंहेन च सह विमानस्थानकस्य कार्याणि परिशीलनं कृतवान्। योगिवर्यः अस्मै निस्थानकाय मर्यादा पुरुषोत्तम श्रीराम विमाननिस्थानकम् इति नामकरणं करिष्यते। बोइंग 37-अधिक-700 एयरबस 9-63 विमानानाम् अवरोहणाय अवकाशः कल्पयिष्यते। आरम्भे अयोध्यायाम् 870-अधिक-100 प्रहल परिमितं विस्तृतं विमानस्थानकम् आसीत्। परम् इदानीं राज्यसर्वकारः 21-अधिक-800 प्रहल भूमिं दत्तवान् इति। अयोध्यायाम् अन्ताराष्ट्रियं विमानस्थानकम् इदं निर्मीयमानं वर्तते। श्रोतारः अग्रे सरामः। प्रशस्ति चयने सुमा फर्मान् च। नवदेहली 23-अधिक-द्विसहस्रतम वर्षस्य क्रीडा प्रशस्ति विजेतॄणां चयनाय सर्वोच्च न्यायालयस्य निवृत्त न्यायमूर्ते ए खानविलकर नेतृत्वे समितिः रचिता। केन्द्र क्रीडा सचिवालयस्य आदेशस्य अनुसारं समित्यां 12 सदस्याः वर्तन्ते। तन्मध्ये कर्णाटक राज्यस्य 2 स्तः। लक्ष्यभेद प्रशिक्षिका सुमा शिरूर भारवाहन फेडरेशन इत्यस्य फरमान भाषा समितो वर्तते। श्रोतारः अग्रे सरामः। अहरः गीता संदेशः विवेकी सर्वकर्माणि त्वीश्वराय अर्पयेत् सदा कर्मयोगस्त्वयं ज्ञेयः गीताचार्यमहं भजे। विवेकी साधक सर्वकर्माण्यपि ईश्वराय एव समर्पयेत् एष एव कर्मयोगः। सुलभोऽयं कर्मयोगः। यत् करोषि यत् अश्नासि यत् जुहोषि ददासि यत् तपस्यासि कौन्तेय तत् कुरुष्व मदर्पणम्। कौन्तेय त्वं यत् करोषि यत् खादसि यत् होमं करोषि यत् दानं करोषि यत् तपः करोषि तत् सर्वं मह्यम् अर्पय कृष्णार्पणम् इति वद। अत्र कर्मयोगस्य रहस्यं सूचितं। साधकाः प्रथमं कर्मयोगं कुर्युः। कर्माणि द्विविधानि लौकिकानि वैदिकानि चेति। लोके सर्वैः सामान्यैः क्रियमाणानि कर्माणि लौकिकानि। भोजनादि कार्यं गृहकार्यं विद्यालयादिषु च क्रियमाणानि कार्याणि सर्वाणि अपि लौकिकानि। वैदिककर्माणि नाम वेदेषु विहितानि शास्त्रीयकर्माणि जप तप होम पूजा नमस्कार यज्ञ यागादीनि सर्वकर्माणि शास्त्रीयाणि कर्माणि इति अभिधीयन्ते। एतेषामेव वैदिक कर्माणि इति नामधेयम्।
एतानि सर्वकर्माण्यपि भगवत संबंधेन भगवते एव समर्पितानि स कर्मयोगः। भगवता जात संबंध एव योगः। प्रारंभिक स्तरे साधकाः एतत् कर्मयोगं कुर्युः एतेन चित्तशुद्धिर्जायते तथा आत्मज्ञान प्राप्तये योग्यता संजायते। श्रोतार अग्रे सरामः। अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतं।